ॐ अज्ञानतिमिरन्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मिलितं येन तस्मै श्रीगुरवे नमः। सरस्वती पारिषद दशमधस्थान चैतन्य मठाचार्य प्रकाशे गोवर्धन गान्धर्विका कायबुह श्रीकुसुम नामा नयनमणि सहचरी स्निग्ध व्रजरामा त्रिनादपि श्लोकमूर्ति वर्णे सुधिजान वन्दी नाम प्रेमानन्दी गुरु श्री समान। नमो विष्णुपदाय कृष्ण पृष्ठाय भूतले श्रीमते भक्ति सिद्धान्त सरस्वती इति नामिने श्रीवासभानुदेवी द्वैताय कृपाब्धये कृष्ण सम्बन्ध विज्ञान दायिनी प्रवीणम। माधुर्यज्जल भावाढ्य श्रीरूपानुग भक्तिद श्री गौर करुणा शक्ति विग्रहाय नमस्ते। नमस्ते गौरवाणी श्रीमूर्तये दिनतारिणी रूपानुग विरुद्धाव सिद्धान्त ध्वान्तहारिणी। वंशाकल्पतरुभ्यश्च कृपा सिन्धुभ्यैव च पतितानां पावनेभ्यो वैष्णवेभ्यो नमो नमः। আজ শ্রী শ্রী গোবর্ধন পূজা, অন্নকূট মহোৎসব এবং শ্রী চৈতন্য মঠাচার্য প্রভুপাদ অনুকম্পিত দশমদস্থানাচার্য শ্রীশিল ভক্তিকুসুম সমন গোস্বামী মহারাজের আবির্ভাব তিথি। আজ আমরা গোবর্ধনের প্রার্থনা দশকম একটু পড়ার চেষ্টা করি। শ্রী শ্রী গোবর্ধন বাস প্রার্থনা দশকম। শ্রী শ্রী গোবর্ধন পাদ পদ্মেভ্যো নমঃ। শ্রী শ্রী গোবর্ধন পাদ পদ্মেভ্যো নমঃ। নিজপতি ভুজদণ্ডচ্ছত্র ভাবং প্রপদ্য প্রতিহত মদধৃষ্টোদ্দণ্ড দেবেন্দ্র গর্ব अतुल पृथुल शैल श्रेणी भूप प्रियं मे निज निकट निवासं देहि गोवर्धन त्वं। प्रमद मदन लीलाः कन्दरे कन्दरे ते रचयति नवजुनोर्द्वन्द्वमस्मिन्न मन्दम् इति किल कलनार्थं लग्नकस्तद्वयोर्मे निज निकट निवासं देहि गोवर्धनत्वम्। अनुपममणिवेदी रत्नसिंहासनोर्वी रुह झरदरसानु द्रोणीसङ्घेषु रङ्गैः सह बालसखिभिः सङ्खेलयन् स्वप्रियं मे निज निकट निवासं देहि गोवर्धनत्वं। रसनिधि नवजूनः साक्षिणीं दानकेलेर् दूती परिमलविद्धां श्यामवेदीं प्रकाश्य रसिकावरकुलानां मदमस्फालयन् मे निज निकट निवासं देहि गोवर्धनत्वं। हरि द्वैतम् अपूर्वं राधिकाकुण्डमात्मा प्रिय सखमिह कण्ठे नर्मणालिङ्ग गुप्तः नवजुवजुगखेलास्तत्र पश्यन् रहो मे निज निकट निवासं देहि गोवर्धनत्वम्। स्थल जलतल सम्पैर्भूरुहोच्छायया च प्रतिपदमनुकालं हन्त संवर्धयन् गाः त्रिजगति निजगोत्रं सार्थकं ख्यापयन् मे निज निकट निवासं देहि गोवर्धनत्वम्। सुरपति कृतदीर्घ द्रहतो गोष्ठरक्षं तव नवगृह रूपस्यन्तरे कुर्वतैव अघबकरिपूर्णोच्चैर्दत्तमानद्रुतं मे निज निकट निवासं देहि गोवर्धनत्वम्। गिरिनृप हरिदास श्रेणी वर्जेति नामामृतमिदमुदितं श्रीराधिका वक्त्रचन्द्रात् व्रज नवतिलकत्वे कलिप्त वेदैस्फुटं मे निज निकट निवासं देहि गोवर्धनत्वम्। নিজ জনযুত রাধা কৃষ্ণ মৈত্রী রসাক্ত ব্রজ নর পশু পক্ষী ব্রাত সৌখৈক্যদাতঃ অগণিত করুণতান্মা মুরীকৃতাতন্থং নিজ নিকট নিবাসং দেহি গোবর্ধনত্বম। নিরূপধি করুণেন শ্রীশচীনন্দনেন ত্বয়ি কপটি শঠোऽপি তৎপ্রিয়েণার্পিতোऽস্মি ইতি খলু মম যজ্ঞাযজ্ঞতাং তামগৃহ্ণन् নিজ নিকট নিবাসং দেহি গোবর্ধনত্বম। রসদ দশকমস্য শ্রীলগোবর্ধনস্য ক্ষিতিধরকুল ভোক্তুর্যः প্রযত্নাদধীতে স সপদি সুখদেহস্মিन् বাসমাসাদ্য সাক্ষাচ্ছুভেদ যুগল সেবা রত্নমাপ্নোতি তূর্ণম। ইতি শ্রীমদ্ রঘুনাথ দাস গোস্বামী বিরচিতং শ্রী শ্রী গোবর্ধনবাস প্রার্থনা দশকং সম্পূর্ণম।